नमो नमः। अहं निधिवडेर्। अद्य वयं माध्यमिकपाठ्यक्रमस्य द्वितीयभागस्य शरीरमाद्यं खलु धर्मसाधनम् इति चतुर्दशं पाठं पठामः। सर्वप्रथमं पाठस्य नाम किं, तस्य कः अर्थः इति ज्ञातव्यं। शरीरम् आद्यं खलु धर्मसाधनम् इति वाक्यस्य सामान्यः अर्थः अस्ति धर्मम् आचरितुं कर्तव्यानि वा पूर्णानि कर्तुं प्रथमं साधनं किम् इत्युक्ते शरीरम् इति एव उत्तरं भवेत्। शरीरेण स्वस्थः मनुष्यः एव सर्वाणि कार्याणि उत्तमरीत्या साधयितुं पारयति। शरीरस्वास्थ्याय नैके उपायाः कथिताः सन्ति। रोगेण जर्जरः मनुष्यः कदापि पूर्णबलेन ध्यानेन कार्यं न करोति। तदर्थं रोगनिवारणार्थं काश्चन सूचनाः केषुचित् ग्रन्थेषु उपलभ्यन्ते। ते ग्रन्थाः नाम आयुर्वेदग्रन्थाः। चरकसंहिता, अष्टाङ्गहृदयं, सुश्रुतसंहिता इति केचन आयुर्वेदस्य प्रसिद्धाः ग्रन्थाः। मनुष्यः यदा रुग्णः भवति तदा वैद्यस्य समीपं गत्वा औषधादिकं स्वीकृत्य पुनः स्वस्थः भवति। आयुर्वेदग्रन्थेषु मानवः निरोगी तिष्ठेत् एतदर्थं करणीयाः नैके उपायाः कथिताः सन्ति। रोगोत्पादनानन्तरं विचारापेक्षया रोगनिवारणाय आदौ एव विचारः सम्यक् इति जगन्मान्यम्। अत एव सद्यः आयुर्वेदस्य प्रसारः सम्पूर्णे विश्वे जायमानः अनुभूयते। कतिचन कर्माणि यदि व्रतरूपेण प्रतिदिनम् अनलसैः भूत्वा क्रियन्ते तर्हि तत् स्वास्थ्यलाभाय एव कल्पते। इस पाठ में निरोगी जीवन बिताने के लिए करने योग्य उपाय बताए गए हैं। कुल मिलाकर यह 9 श्लोक है जो सुबह उठना, दंत धावन, व्यायाम, अभ्यंग, स्नान और भोजन के बारे में हमें अगवाह करते हुए उन विधियों के महत्व समझाते हैं। ये ऐसे कुछ नियम हैं जो हमारे पूर्वजों ने 1000 साल के निरीक्षणों के पश्चात सुझाए हैं। इन्हें नित्य कर्म कहा जाता है। आयुर्वेद के इन नियमों को समझकर हम हमारे आचरण में उन्हें स्वीकार करके हमारा जीवन और सजग बना सकते हैं। अस्य पाठस्य भागः मूलतः चरकस्य ग्रन्थात् उद्धृतः। आदौ तावत् अहं पाठे विद्यमानान् सर्वान् श्लोकान् सकृत् पठामि। प्रथमः एकांशः प्रातः जागरणं दन्तधावनं च। ब्राह्मे मुहूर्ते उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः सर्वमेव परित्यज्य शरीरमनुपालयेत्। आपोत्थिताग्रं 2 कालौ कषायकटुतिक्तकं भक्षयेद्दन्तपवनं दन्तमांसान्यबाधयन्। निहन्ति गन्धं वैरस्यं जिह्वा दन्तास्य जम्मलं। निष्कृष्य रुचिमाधत्ते सद्यो दन्तविशोधनं। व्यायामः च अभ्यङ्गः च। शरीरायासजननं कर्म व्यायाम उच्यते। लाघवं कर्म सामर्थ्यं दीप्ताग्निर्मेधसः क्षयः। विभक्तघनगात्रत्वं व्यायामादुपजायते। अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः। दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्तार्ढ्यकृत्। नैर्मल्यं भावशुद्धिश्च विना स्नानं न युज्यते। तस्मात् कायविशुद्ध्यर्थं स्नानमादौ विधीयते। दीपनं वृष्यमायुष्यं स्नानमोजो बलप्रदं। कण्डुक्षयस्वेदतन्द्रा दुर्दाह पाप्मजित्। भोजनान्ते पिबेत् तक्रं वासरान्ते पिबेत् पयः। निशान्ते च पिबेत् वारी त्रिभिरोगो न जायते। हिताशी स्यान्मिताशी स्यात् कालभोजी जितेन्द्रियः। पश्यन् रोगान् बहून् कष्टान्
बुद्धिमान् विषमाशनात्। इदानीं पठनोत्तरम् एकैकं श्लोकं पठामः। प्रथम एकांशे प्रातः जागरणं, दन्तधावनम् इति विषयम् आधारितं श्लोकत्रयं वर्तते। ब्राह्मे मुहूर्ते उत्तिष्ठेत्, स्वस्थो रक्षार्थमायुषः, सर्वमेव परित्यज्य शरीरम् अनुपालयेत्। अस्य श्लोकस्य अन्वयः करणीयः चेत् सर्वप्रथमम् अन्वयः नाम किम् इति वदामि। संस्कृते महता प्रमाणेन पद्यरचना विद्यते। ते इमे श्लोकाः वा इमानि सुभाषितानि न सर्वदा कर्ता कर्म क्रियापद इति क्रमेण दृग्गोचराणि भवन्ति। विभक्तिद्वारा शब्दानाम् अर्थनिर्णयः भवति, न तु वाक्ये विद्यमानस्य स्थानकारणेन। इति कारणात् संस्कृतलेखने, विशेषतः पद्यलेखने महता प्रमाणेन शब्दस्थानसन्दर्भे स्वातन्त्र्यं लेखकैः अनुभूतं दृश्यते। परं सामान्यवाक्यम् एव ज्ञानाय सारल्यं कल्पयति। इति कारणात् श्लोकानाम् अन्वयः क्रियते, येन सौकर्यं साध्यते। संस्कृत में श्लोकों में कर्ता, कर्म, क्रियापद का कोई विशिष्ट क्रम नहीं रखा जाता। वृत्त यानी मीटर में बिठाने के लिए शब्द यहाँ वहाँ लिखे जाते हैं। उनका कर्ता, कर्म, क्रियापद इस क्रम से लगाना और बाकी सारे विभक्तियों के शब्द ज़रूरत के अनुसार बीच में लिखना और सारे विशेषण अपने अपने विशेषों के साथ लिख देना ही अन्वय कहलाता है। एकम् उदाहरणं पश्यामः। बालकः फलं खादति। ये वाक्य फलं बालकः खादति, खादति बालकः फलं, खादति फलं बालकः, बालकः खादति फलं, इतने तरीक़ों से कहा जा सकता है और उन सब के अर्थ में कोई परिवर्तन नहीं होता है। अर्थ के लिए बालकः ये कर्ता प्रथम, फलम यह कर्म द्वितीय और खादति यह क्रियापद अंत में आने से वाक्य झट से समझ में आता है। इसी प्रकार श्लोकों के अन्वय करते वक्त पहले क्रियापद ढूंढना चाहिए। सामान्यतः जितने क्रियापद श्लोक में आते हैं उतने वाक्य हमें मिल जाते हैं। फिर उनके कर्ता, कर्म जानकर हम उनसे साधारण वाक्य प्राप्त करते हैं। अभी इस पहले श्लोक में 2 क्रियापद हैं, उत्तिष्ठेत और अनुपालयेत। इसीलिए यहाँ देखिए कि अन्वय में हमें 2 वाक्य मिल गए। स्वस्थः आयुषः रक्षार्थं ब्राह्मे मुहूर्ते उत्तिष्ठेत इति प्रथमं वाक्यं। सर्वम् एव परित्यज्य शरीरम् अनुपालयेत इति द्वितीयं वाक्यं। स्वस्थः पदं प्रथमायां विद्यते इति कारणेन तत् कर्तारूपेण प्राप्यते। स्वस्थः उत्तिष्ठेत यह वाक्य मिल गया जहाँ बाकी विभक्ति वाले शब्द जैसे ब्राह्मे मुहूर्ते, आयुषः रक्षार्थं बीच में डाले हैं। भावार्थं पश्यामः। निरोगः स्वस्थः जनः सूर्योदयात् पूर्वमेव ब्राह्मे मुहूर्ते, सूर्योदयात् पूर्वं घण्टाद्वयं ब्राह्ममुहूर्तः कथ्यते। शय्यां त्यजेत् उत्तिष्ठेत्। सर्वतः अधिकं शरीरस्य रक्षणं महत्वपूर्णम् अस्ति, अतः तत्प्रति सर्वप्रथमं ध्यानं दातव्यम्। अनुपालयेत्। यदि शरीरं स्वस्थं नास्ति तर्हि किमपि कार्यं कर्तुं नरः समर्थः न भवति। अस्य श्लोकस्य एकैकपदं परिचाययामः। ब्राह्मे इति पदं ब्राह्म इति अकारान्त पुल्लिङ्गस्य मूलशब्दस्य सप्तमी एकवचनं। तथैव मुहूर्ते इति पदमपि सप्तमी एकवचनम् एव। उत्तिष्ठेत् इति पदम् उत् अधिकस्थाधातोः विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनं। स्वस्थः इति पदं स्वस्थ इति मूलशब्दस्य पुल्लिङ्गे प्रथमा एकवचनं। रक्षार्थम् इति पदे समासः वर्तते। रक्षायै इदम् इति चतुर्थी तत्पुरुषः समासः अयम्। आयुषः इति पदम् आयुस् इति सकारान्त नपुंसकलिङ्गपदस्य षष्ठी एकवचनं। सर्वमिति सर्वनामरूपं।
द्वितीया एकवचनं। परित्यज्य इति परि उपसर्गकपूर्वकं त्यज इति धातोः ल्यप् प्रत्ययान्तरूपम्। शरीरम् इति नपुंसकलिङ्गं। परं प्रश्नः प्रथमा वा द्वितीया? तर्हि वाक्ये सन्दर्भं दृष्ट्वा ज्ञायते कर्मपदं तत्, अतः तत्र द्वितीयायाम् एव। अनुपालयेत् इति अनु अधिकपालधातोः विधिलिङ्गकारे प्रथमपुरुषः एकवचनं। पाठे सन्धयः अपि सन्ति। अस्मिन् श्लोके के सन्धयः सन्ति? स्वस्थो रक्षार्थमायुषः। स्वस्थः अधिकं रक्षार्थम् अधिकम् आयुषः। सर्वमेव, सर्वम् अधिक एव। शरीरमनुपालयेत्, शरीरम् अधिक अनुपालयेत्। प्रकृतिप्रत्ययविभाजनं पश्यामः। प्रकृतिः नाम मूलधातुः। कः प्रत्ययः? तस्य विभाजनं कुर्मः। परि इति उपसर्गः, त्यज इति मूलधातुः, ल्यप् इति प्रत्ययः। इस श्लोक में हमें जल्दी उठने की आदत डालने को कहा गया है। वह काल अमृत काल जाना जाता है। सूर्योदय से पहले उठने से हमें ज़्यादा से ज़्यादा शुद्ध हवा मिल सकती है, जो हमें पूरी दिन की ताकत इकट्ठा करने में सहायक हो सकती है। अंग्रेजी में एक कहावत है, अर्ली टू बेड एंड अर्ली टू राइज मेक्स अ मैन हेल्दी, वेल्दी एंड वाइज। तो हम कल से ही जल्दी उठना शुरू करेंगे, है ना? पुनरेकवारं प्रथमं द्वितीयं च श्लोकौ पठामि। ब्राह्मे मुहूर्ते उत्तिष्ठेत्, स्वस्थो रक्षार्थमायुषः। सर्वमेव परित्यज्य शरीरमनुपालयेत्। आपोत्थिक्ताग्रं द्वौ कालौ कषायकटुतिक्तकं। भक्षयेत् दन्तपवनं दन्तमांसान्यबाधयन्। यह दूसरा श्लोक हमें दंत धावन कैसे करना चाहिए उसकी जानकारी देता है। आपोत्थिक्ताग्रम द्वौ कालौ कषाय कटुतिक्तकम। भक्षयेत् दन्तपवनं दन्तमांसान्यबाधयन्। अन्वयः कः भवेत्? कषाय कटु तिक्तकम् आपोत्थित अग्रम दन्तपवनं दन्तमांसानि अबाधयन् द्वौ कालौ भक्षयेत्। एकैकं पदं परिचाययामः। कषाय कटुतिक्तकं। कषायं च कटु च तिक्तकं च एतेषां समाहारः समाहारद्वन्द्वसमासः। एताः तिस्रः रुचयः भवन्ति। कषाय कसैला, कटु तीखा, तिक्त कड़वा। आपोत्थित अग्रम। आ अधिक अप अधिक उत् अधिक स्था अधिक क्त इति प्रत्ययः अस्ति। आपोत्थितम् अग्रम यस्य सः बहुव्रीहिः समासः। द्वितीया एकवचनं। दन्तपवनम् इति पदस्य विशेषणरूपेण प्रयुक्तम्। दन्तपवनमिति शब्दः दन्तानां पवनं षष्ठीतत्पुरुषसमासः। कः अर्थः अस्य शब्दस्य? तर्हि पवनम् इत्यत्र ल्युट् प्रत्ययः। पुनाति नाम पावयति, स्वच्छं करोति इति पवनं। नपुंसकलिङ्गे द्वितीया एकवचनं, यतः एतत् कर्मपदं भक्षयेत् इति क्रियापदस्य। दन्तमांसानि, दन्तानां मांसानि, षष्ठीतत्पुरुषः। अबाधयन्, अत्र नयतत्पुरुषसमासः, न बाधयन्। बाधयन् इति रूपं किं? बाधधातोः णिच् प्रत्ययसहितं शत्रुप्रत्ययान्तं पुल्लिङ्गे प्रथमा एकवचनं। द्वौ इति द्विसंख्यावाचकस्य पुल्लिङ्गे प्रथमा विभक्तौ द्विवचनं। यतः कालौ इति पदस्य विशेषणमिदं। कालौ इति रूपं काल इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तौ द्विवचनं। द्वौ कालौ इत्यस्य अर्थः द्विः अर्थात् द्विवारं। नाम प्रातः उत्थाय रात्रौ शयनात् पूर्वं च दन्तपवनं भक्षयेत्। कषाय कटु तिक्तकम् आपोत्थित अग्रम दन्तपवनं दन्तमांसानि अबाधयन् द्वौ कालौ भक्षयेत्
अस्य भावार्थः वृक्षस्य तादृशं कषायकटुतिक्तं शाखाखण्डं स्वीकृत्य दन्तमांसानां पीडां विना दिने 2 बारं दंतधावनं करणीयम्। हिंदी भाषायां जिस वृक्ष की टहनी जैसी दातुन कसैली, कड़वी या तीखे स्वाद की हो, उसका अगला भाग कुचल कर उसका ब्रश सा बनाकर मटसूड़ों को हानि पहुँचाए बिना उससे प्रातःकाल और सायंकाल दांत साफ करने चाहिए। यहाँ मैं विशेष रूप से बताना चाहूँगी कि आजकल ऐसी दातुन बड़े बड़े दुकानों में बड़ी महंगी बिकती है और पैसे वाले लोग वह खरीदते भी हैं, जो हमारे पूर्वजों ने घर में ही आसानी से पाई और उसका प्रयोग तक किया। पुनरेकवारं द्वितीयं तृतीयं च श्लोकं पठामि। यतः तत्र तृतीये श्लोके अस्य दन्तधावनस्य लाभाः कथिताः सन्ति। आपोत्थिताग्रं 2 कालौ कषायकटुतिक्तकं भक्षयेत् दन्तपवनं दन्तमांसान्यबाधयन् निहन्ति गन्धं वैरस्यं जिह्वादन्तास्यजं मलं निष्कृष्य रुचिमाधत्ते सद्यो दन्तविशोधनम्। इदानीम् अस्य तृतीयश्लोकस्य अन्वयं पश्यामः। दन्तविशोधनं गन्धं वैरस्यं च निहन्ति जिह्वादन्त आस्यजं मलं निष्कृष्य सद्यः रुचिम् आधत्ते। एकैकं रूपं परिचयामः। दन्तविशोधनं दन्तानां विशोधनं षष्ठी तत्पुरुषसमासः। विशोधनमिति शब्दः कथं? विशेषेण शोधनं प्रादितत्पुरुषः। शोधनं पदे शुद्धधातोः ल्युट् प्रत्ययान्तं रूपं। नपुंसकलिङ्गे प्रथमा एकवचने शोधनं। गन्धं गन्ध इति अकारान्तपदस्य पुल्लिङ्गे द्वितीया एकवचनं। वैरस्यं विरसस्य भावः। शै इति तद्धितप्रत्ययस्य द्वितीया एकवचनस्य रूपमिदं। च इति अव्ययपदं। निहन्ति नि उपसर्गपूर्वकं हनधातोः लट् लकारे प्रथमपुरुषे एकवचनं निहन्ति इति रूपं। जिह्वादन्तास्य जिह्वा च दन्ताः च आस्यं च द्वन्द्वसमासः। अत्र ध्यातव्यं यत् पुस्तके 44तमे पृष्ठे अस्य स्पष्टीकरणसन्दर्भे आस्यश्च इति पुल्लिङ्गे लिखितं रूपम् अयोग्यं। तत् आस्यं च इति नपुंसकलिङ्गे आवश्यकम्। जिह्वादन्त आस्यजं जिह्वा दन्त आस्येभ्यः जातम् उपपदतत्पुरुषसमासः। नपुंसकलिङ्गे द्वितीया एकवचनं रूपं। यतः मलम् इति पदस्य विशेषणं तत्। मलं मल इति मूलशब्दः नपुंसकलिङ्गे द्वितीया एकवचनं। निष्कृष्य इति किं रूपं? निस् इति उपसर्गः कृष इति धातोः ल्यबन्तं ल्यप् प्रत्ययेन योजितं रूपं। सद्यः इति अव्ययपदं। रुचिं रुचि इति इकारान्तपदस्य स्त्रीलिङ्गे द्वितीया एकवचनम्। आधत्ते इति किं रूपम्? आ उपसर्गपूर्वकं धा धातोः आत्मनेपदे लट् लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपम्। कः अस्य श्लोकस्य भावार्थः? दन्तधावनेन दन्तानां मुखस्य जिह्वायाः च गन्धं वैरस्यं नश्यति, भोजनं प्रति रुचि वर्धते। लेखक दातुन करने के लाभ बताता हुआ कहता है कि प्रतिदिन दातुन के प्रयोग से मुख की दुर्गंध, दुस्वाद और फीकापन दूर हो जाता है। जीभ, दांत और मुख का मल साफ होने से भोजन के प्रति स्वाभाविक रुचि उत्पन्न होती है। इदानीं चतुर्थं श्लोकं पठामः। यत्र व्यायामस्य महत्त्वं विशदीकृतं। शरीरायासजननं कर्म व्यायाम उच्यते, लाघवं कर्म सामर्थ्यं दीप्ताग्निर्मेधसः क्षयः, विभक्तघनगात्रत्वं व्यायामादुपजायते। अन्वयः अस्ति शरीरायासजननं कर्म
व्यायामः उच्यते। व्यायामात् लाघवं कर्मसामर्थ्यम्, अग्निः दीप्तः, मेधसः क्षयः, विभक्तघनगात्रत्वम् उपजायते। एकैकं रूपं पश्यामः। शरीरायासजननं, शरीरस्य आयासः, शरीरायासस्य जननं, द्वौ अपि षष्ठीतत्पुरुषसमासौ। प्राप्तः शब्दः नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने, यतः कर्मन् इति मूलशब्दस्य तद् विशेषणं। कर्म इति अत्र नपुंसकलिङ्गे प्रथमा एकवचनौ प्रयुक्तं। व्यायामः, व्यायाम इति अकारान्त पुल्लिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनम्। उच्यते इति किं रूपं? वचधातोः कर्मवाच्ये लट् लकारे प्रथमपुरुषः एकवचनम्। अत्र एकं विशेषं वदामि। वकारस्य उकारे परिवर्तनम् इति सम्प्रसारणं कथ्यते। शरीरायासजननं कर्म व्यायामः उच्यते इति अनेन वाक्येन व्यायामस्य व्याख्या विहिता। किं नाम व्यायामः? शरीरे प्रयासः, आयासः, गतिः, काचित् श्रान्तिः जायेत, तथा शरीराङ्गानां चालनं व्यायामः कथ्यते। अग्रिमे भागे व्यायामेन के लाभाः जायन्ते इति कथितमस्ति। लाघवं, लाघव इति अकारान्तशब्दस्य द्वितीया विभक्तौ एकवचनं। कर्मसामर्थ्यं, कर्मणि सामर्थ्यं, सप्तमी तत्पुरुषसमासः। दीप्ताग्निः, दीप्तः अग्निः, कर्मधारयसमासः। मेधसः इति किं रूपं? मेधस् इति सकारान्तनपुंसकलिङ्गशब्दस्य षष्ठीविभक्तेः एकवचनं। क्षयः, किं रूपमिदं? क्षय इति मूलशब्दस्य पुल्लिङ्गे प्रथमाविभक्तौ एकवचनं। विभक्तघनगात्रत्वम् इति अत्र समासः अस्ति। विभक्तानि घनानि च गात्राणि इति कर्मधारयसमासः। विभक्तघनगात्राणि तेषां भावः इति विभक्तघनगात्रत्वम्। नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचनं पुनः। व्यायामात् इति किं रूपं? व्यायाम इति अकारान्तपुल्लिङ्गशब्दस्य पञ्चमी विभक्तौ एकवचनं व्यायामात् इति रूपम्। उपजायते इति किं रूपम्? उप इति उपसर्गपूर्वकजनधातोः कर्मवाच्ये यक् प्रत्यययोगेन लट् लकारे प्रथमपुरुषस्य एकवचनम् उपजायते इति रूपम्। भावार्थः कः श्लोकस्य? मानवस्य जीवने व्यायामस्य अतीव महत्त्वं वर्तते। यतो हि व्यायामेन कर्मसामर्थ्यम् एधते, अग्निः दीप्तः भवति, गात्रेषु च दृढ़ता संपद्यते। हिंदी भाषायां शरीर में गति उत्पन्न करने वाली क्रिया को व्यायाम कहते हैं। व्यायाम करने से शरीर में हल्कापन आता है, काम करने की क्षमता बढ़ती है। अग्नि यानी जठराग्नि, पेट की आग बढ़ती है। शरीर की चर्बी का नाश होता है तथा अंग सुगठित हो जाता है। शरीरायास जननम कर्म व्यायाम उच्यते। लाघवं कर्म सामर्थ्यं दीप्ताग्निर्मेधसः क्षयः। विभक्तघनगात्रत्वं व्यायामादुपजायते। अभ्यङ्गमाचरे नित्यं सजराश्रमवातः। दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वदार्ढ्यकृत्। अस्मिन् प्रथम एकांशस्य अन्तिमे श्लोके अभ्यङ्गस्य महत्त्वं विशदीकृतम्। अन्वयः कः भवेत् अस्य? नित्यम् अभ्यङ्गम् आचरेत्। सः जराश्रमवातः दृष्टिप्रसादपुष्ट्यायुः स्वप्न
सुत्वक् दार्ढ्यकृत् भवति। नित्यम् अभ्यङ्गाचरणेन के के लाभाः सन्ति? जरा श्रम वातः। रूपं पश्यामः। जरा च श्रमः च वातः च जराश्रमवाताः इति द्वन्द्वसमासः। तान् हन्ति, जराश्रमवातान् हन्ति, विनाशयति इत्यर्थे उपपदतत्पुरुषसमासः जराश्रमवातः इति रूपम्। अभ्यङ्गेन तु श्रमः दूरी भवति, वृद्धावस्था दूरं गच्छति, वातदोषाः अपि नश्यन्ति। वार्धक्य श्रम वातरोगनाशकः व्यायामः खलु। दृष्टि प्रसाद पुष्ट्यायुः स्वप्न सुत्वक् दार्ढ्यकृत् एकः दीर्घः समासः अस्ति। दृष्टिश्च प्रसादश्च पुष्टिश्च आयुश्च स्वप्नश्च सुत्वक् नाम शोभनात्वक् च दार्ढ्यं च इति दीर्घः द्वन्द्वसमासः कश्चन। एतत् सर्वं करोति इति उपपद तत्पुरुषसमासः अस्ति। कृत् इति क्रूधातोः क्विप् प्रत्ययान्तं नपुंसकलिङ्गे प्रथमा एकवचनौ रूपम्। व्यायामेन दृष्टिः सुदृढा भवति, तथैव प्रसन्नता प्राप्यते, शरीरस्य पुष्टिः जायते, आयुः वर्धते, सम्यक् निद्रा प्राप्यते, नाम स्वप्नः अपि प्राप्यते। यदा मनुष्यः सम्यक् निद्राति तदा एव स्वप्नलाभः भवति। जागरितस्य कुतः स्वप्नः? व्यायामेन त्वक् शोभना जायते, त्वचः सौन्दर्यं वर्धते इति आशयः। व्यायामेन शरीरे दृढता अपि संपद्यते। एवं व्यायामस्य 10 लाभाः अत्र वर्णिताः सन्ति। अब यही लाभ कौन से हैं उसकी हिंदी में जानकारी करते हैं। व्यायाम क्या क्या करता है? व्यायाम वृद्धावस्था दूर करता है, व्यायाम थकान मिटाता है, व्यायाम वायु रोगों का नाश कराता है, व्यायाम नेत्रों की ज्योति बढ़ाता है, व्यायाम मन प्रसन्न करता है, व्यायाम शरीर पुष्ट करता है, व्यायाम आयु बढ़ाता है, व्यायाम अच्छी निद्रा लाने में मदद करता है, व्यायाम त्वचा का रंग निखारता है और व्यायाम शरीर मजबूत बनाता है। एवं प्रकारेण अस्माभिः अद्य अस्य पाठस्य प्रथम एकांशः पठितः। अग्रिमे सत्रे द्वितीयम् एकांशं पठिष्यामः। तावत् शुभमस्तु।